देवीकवचं अस्य श्रीचण्डिगाकवचस्य ब्रह्मा ऋषिः अनुष्टुप्छन्दः चामुण्डादेवता अङ्गमन्यासोक्तमादरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बाप्रीत्यर्थे सप्तशती विनियोगः ॐ नमश्चण्डिकायै मार्कण्डेय उवाच यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यादं तन्मे ब्रूहि पितामह ब्रह्मोवाच अस्तिगुह्यतमं विप्र सर्वभूतोपकारकं देव्यास्तु कवचं पुण्यं तच्छृणुष्व महामुने प्रथमं शैलपुत्रीदि द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रखण्डेदि कुष्माण्डेदि च दुर्धकम् पञ्चमं स्कन्दमादेदि षष्ठं कात्यायनीदि च सप्तमं कालरात्रीदि महागौरीदि चाष्टमं नवमं सिद्धिदा प्रोक्ता नवदुर्गा प्रकीर्तिदा त्यानेतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्येगधोरणे विषमे दुर्गमे चैव भयार्ता शरणं गदा न तेषां जायते किञ्चित् अशुभं ऋणसङ्गडे नापदं तस्य पश्यामि शोकदुःखभयं नहि यैस्तु भक्त्या स्मृदा नूनं तेषा मृद्धिप्रजायते प्रेदसंस्थादु चामुण्डा वाराही महिषासना ऐन्द्री गजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना ब्राह्मी हंस समारूढा सर्वाभरणभूषिता नानाभरणशोभाढ्या नानारत्नोवशोभिदा दृश्यन्दे रथमारूढा देव्यक्रोधसमाकुला शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेडकं तोमरं चैव परशुं पाशमेव च कुन्दायुधं त्रिशूलं च शार्गायुधमनुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्द्यायुधानिथं देवानां च हिदाय वै महाबले महोत्साहे महाभयविनाशिनी त्राहि मां देवि दुष्प्रेक्षी शत्रूणां भयवर्धिनि प्राच्यां रक्षतु मामैन्द्री आत्मेयामग्निदेवता दक्षिणेव दु वाराहि नैऋत्यां प्रदीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी उदीच्यां पादुकौबेरी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेद् अधस्ताद् तथा एवं दश दिशो रक्षेत् चामुण्डा शववाहना जयामे चाग्रदपादु विजया पादु पृष्ठदा अजिदा वामपार्श्वे तु दक्षिणे चापराजिता शिखामुद्योदिनी रक्षेद उमा व्यवस्थिता मालाधरी ललाडे च भ्रुवौ रक्षेद्यशस्विनी त्रिनेत्रा च भ्रुवोर्मध्ये यमखण्डा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रयोर्द्वारवासिनी कपोलौ कालिका रक्षेद् कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च च चर्चिया अथरे चामृतकला जिह्वायां तु सरस्वती दन्दान् रक्षतु कौमारी कण्ठमध्ये तु चण्डिया खण्डियां चित्रखण्डा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायां भद्रगालीज, च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिः कण्ठे नळकूबरी खड्गधारिण्युभौ स्कन्धौ बाहुमे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चाङ्गुलीषु च नखांशूलेश्वरी कुच्छौ। कुक्षौ नलेश्वरी। स्तनौ रक्षेन्महादेवी मनश्शोगविनाशिनी हृदयं ललितादेवी ह्युदरं शूलधारिणी नाभिं च कामिनी रक्षेद् गुह्यं गुह्येश्वरी तथा भूतनाथा च मे ड्रं मे गुदम् महिषवाहिनी कट्यां भगवदी रक्षेदजानुनी विन्ध्यवासिनी जम्खे महाबला प्रोक्ता जानुमध्ये विनायकी गुल्फयोर्नारसिंहे च पादपृष्ठेमितौजसी पादाङ्गुली श्रीधरी च पादाथस्थलवासिनी नखान् दंष्ट्राकराळी च केषांश्चैवोर्ध्वकेशिनी कौबेरी त्वचं वागीश्वरी तथा रिक्तमज्जा वसा मांसान्यस्थिमेधांसि पार्वती आन्द्राणि कालरात्रिश्च पित्तञ्च मुगुडेश्वरी पद्मावती पद्मकोशे ज्वालामुखी ज्वालामुखीनखज्वालाम् अभेद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धिं रक्ष मे धर्मचारिणि प्राणापानौ तथा व्यान समानोदानमेव च यशकीर्तिं च लक्ष्मीं च सदा रक्षतु चक्रिणि गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् रक्षेन्महालक्ष्मीः भार्यां रक्षतु भैरवी मार्गं क्षेमकरी रक्षेद् विजया सर्वदस्थिदा रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवि जयन्ति पावनाशिनी पदमेकं न गच्छेत् यदिच्छेत् कवचेनावृतो नित्यं यत्र यत्र हि गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकामिका यं यं चिन्तयदे कामं तं तमाप्नोति निश्चितम् परमैश्वर्यमदुलं प्राप्स्यदे भोदले पुमान् निर्भयो जायते मर्त्य सङ्ग्रामेश्वपराजिद त्रैलोक्ये तु पूज्य कवचेनावृद पुमान् इदं तु देव्या कवचं देवानामपि दुर्लभम् यपठेत् प्रयदो नित्यं त्रिसन्ध्यं दैवी कला भवेत् तस्य त्रैलोक्ये चापराजिद जीवेद्वर्षशतं साग्रम् अभमृत्युविवर्जिता नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादय स्थावरं जङ्गमं चापि कृत्रिमं चापि यद्विषम् आभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव जलजाश्च उपदेशिका कुलजा माला सहजाकुलजामाला डागिनीशागिनी तथा अन्तरिक्षचराखोरा दागिन्यश्च महाबला गृहभूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेदाला कूष्माण्डाभैरवादय नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मानोन्नतिर्भवेद्राज्ञ तेजोवृद्धिकरं वरं यशसा वर्तते सोऽपि कीर्तिमण्डितभूतले जभेत् सप्तशदीं चण्डीं कृत्वा दुकवचं पुरा यावद्भूमण्डलं तिष्ठेद् स शैलवनकाननं मेदिन्यां सन्दति पुत्रपौत्रिकी देहान्दे परमं स्थानं യത്സുരൈരവിദുർഭം പ്രോതി പുരുഷോ നിത്യം മയാ പ്രീവരാഹപുരാണേ ഹരിഹരബ്രഹ്മവിരചിതം കവചം